कंचनवत्रोत्तमस्य ओमचन्द्रनामस्य लक्ष्मीप्रकाशनामस्य सावणस्य चन्द्रनवत्रोत्तमस्य जगन्नामस्य भैरवनामस्य हरितेजनामस्य हरितगौरीवेङ्कटनामस्य प्रकटनवत्रोत्तमस्य अप्पारनामस्य श्रीमन्नामस्य लक्ष्मीनामस्य भगवान्नामस्य सुजातनामस्य धात्रीनामस्य
अम्मलोकत्रस्य नामदेशस्य नामदेशस्य उर्वलोकत्रस्य नामदेशस्य साम्राज्यो नामदेशस्य मेदिमालोकत्रस्य लक्ष्मण नामदेशस्य ऋणवाजुः नामदेशस्य रमादेव नामदेशस्य मदनलोकत्रस्य नामदेशस्य मृदेशस्य नामदेशस्य वेंकटेश्वरी नामदेशस्य गणलोकत्रस्य वेंकटकृष्ण नामदेशस्य श्रावणी नामदेशस्य नवलोकत्रस्य ऋणवाजुः नामदेशस्य वेंकटराम नामदेशस्य माधवलोकत्रस्य रमादेव नामदेशस्य लक्ष्मीवृद्धं नामदेशस्य महालोकत्रस्य नामदेशस्य भुजाधर नामदेशस्य मोक्षलोकत्रस्य मंगलबाबू नामदेशस्य सुधाधर नामदेशस्य गंगाधरलोकत्रस्य वेंकटेश्वर नामदेशस्य वेंकटरमण नामदेशस्य अष्टलोकवादोनिवासस्य चंद्रलोकत्रस्य नामदेशस्य भुजेश्वरी नामदेशस्य मंगललोकत्रस्य ऋणवाधर नामदेशस्य राजलक्ष्मी नामदेशस्य गोपालोकत्रस्य सत्यनारायण नामदेशस्य विजयलक्ष्मी नामदेशस्य ऐरलोकत्रस्य वेंकटेश्वर नामदेशस्य सुनील कुमार नामदेशस्य मौलिका नामदेशस्य गोपालोकत्रस्य बालगणित नामदेशस्य जलदा नामदेशस्य गोपालोकत्रस्य ऋणवाधर नामदेशस्य श्रीन्द्र नामदेशस्य चंद्रलोकत्रस्य नागेश्वर नामदेशस्य नागम नामदेशस्य गोपालोकत्रस्य सूर्य नागेश्वर नामदेशस्य सुनील नामदेशस्य सोमोत्रस्य कुमार नामदेशस्य काव्य नामदेशस्य अष्टलोकवासस्य मिलिलोकत्रस्य मृदेशस्य नामदेशस्य जयसुधा नामदेशस्य कमलचंद्रलोकत्रस्य यशवंत नामदेशस्य कौशल्यादेव नामदेशस्य कमलोकत्रस्य वनचंद्रादेव नामदेशस्य लक्ष्मी नामदेशस्य जगदेवलोकत्रस्य कृष्णादेव नामदेशस्य लक्ष्मीवृद्धं नामदेशस्य उल्लोकत्रस्य हरिवासव नामदेशस्य इंदिराज्योति नामदेशस्य उल्लोकत्रस्य वेंकटेश्वरं नामदेशस्य वनचंद्रादेव नामदेशस्य राजेश्वरी नामदेशस्य कुटुंबारा अष्टलोकवासस्य पद्मनाभस्य वेंकटरामाराव नामदेशस्य वाणी नामदेशस्य कमलवासस्य वेंकटेश्वर नामदेशस्य श्रीदेवी नामदेशस्य वडवालोकत्रस्य वेंकटेश्वर नामदेशस्य अरुणकुमार नामदेशस्य बाबुलोकत्रस्य लक्ष्मी कुमार नामदेशस्य अजय नामदेशस्य अनंतकुमार नामदेशस्य धन्यलोकत्रस्य कृष्णाराव नामदेशस्य भारती नामदेशस्य कमलवासस्य नागचंद्रेश्वर नामदेशस्य भवानी नामदेशस्य नागलोकत्रस्य रामाराव नामदेशस्य निग्रहवम नामदेशस्य कमलवासस्य नागराज नामदेशस्य नागराणी नामदेशस्य अश्वलोकवासस्य सुंदरस्य वक्त्रस्य सुधाकर नामदेशस्य सरोज नामदेशस्य गंधर्वस्य निकांत नामदेशस्य दिनेश नामदेशस्य अचनलोकत्रस्य विनोदकुमार नामदेशस्य सुरेश नामदेशस्य दिनेश सत्यवती नामदेशस्य वेंकटेश्वर नामदेशस्य दिनेश नामदेशस्य अचनलोकत्रस्य नामदेशस्य इंदिरा नामदेशस्य आर्यलोकत्रस्य यदवंदे नामदेशस्य वेंकटरमण नामदेशस्य वडवालोकत्रस्य रामादेव नामदेशस्य पद्मावती नामदेशस्य कुटुंबारा अष्टलोकवासस्य कमलवासस्य ऋणवाधर नामदेशस्य कुल्लम नामदेशस्य कैवल्यवत्रस्य भास्करराव नामदेशस्य शंकरम नामदेशस्य गंगाधरवत्रस्य रामकृष्ण नामदेशस्य कुमेर नामदेशस्य काशी विश्वनाथवत्रस्य रामाचार्य नामदेशस्य श्रीलोकवासस्य भगवतवत्रस्य हरिकृष्ण नामदेशस्य भगवतवत्रस्य हरिकृष्ण नामदेशस्य लक्ष्मण नामदेशस्य शनिदेवत्रस्य नामदेशस्य कुमार नामदेशस्य कमलवासस्य नामदेशस्य नागलक्ष्मी नामदेशस्य पुट्टलोकत्रस्य नामदेशस्य धनलक्ष्मी नामदेशस्य पुण्डरीकाक्षवत्रस्य विष्णुवत्र नामदेशस्य सीता महालक्ष्मी नामदेशस्य कलकट्टवत्रस्य नामदेशस्य सीतम नामदेशस्य कमलवासस्य कृष्ण नामदेशस्य साम्राज्य नामदेशस्य कमलवासस्य महेश्वर नामदेशस्य जयश्री नामदेशस्य चंद्रलोकत्रस्य जंके नामदेशस्य सैदया नामदेशस्य यन्नलोकत्रस्य नागेश्वर नामदेशस्य नामदेशस्य वागण्डवत्रस्य सत्यनारायण नामदेशस्य लक्ष्मी नामदेशस्य कमलवासस्य वेंकटनारायण नामदेशस्य अंजम नामदेशस्य देवकुटुंबारा अश्वलोकवासस्य उतकोलवत्रस्य कृष्णारेड्डी नामदेशस्य नागमण नामदेशस्य रघुकुलवत्रस्य वेंकटेश्वर नामदेशस्य विजयलक्ष्मी नामदेशस्य वैभववत्रस्य वेंकटेश्वर नामदेशस्य चित्तम नामदेशस्य रोजवारवत्रस्य नामदेशस्य महादेव नामदेशस्य यमनवत्रस्य नामदेशस्य लक्ष्मी नामदेशस्य यमनवत्रस्य नामदेशस्य कुमार नामदेशस्य कुमारवत्रस्य मृदेशस्य नामदेशस्य सीता महालक्ष्मी नामदेशस्य ऋणवारवत्रस्य लक्ष्मी नामदेशस्य सीता नामदेशस्य वनवत्रस्य नागेश्वर नामदेशस्य राजेश्वरी नामदेशस्य
गजबलवतस्य कीर्तिप्रियनामदेवत्याः नागलोकस्य वेङ्कटेश्वरनामदेवस्य सौम्यनामदेवत्याः सुमनलोकस्य वेङ्कटायनामदेवस्य दुर्गावतीनामदेवत्याः वंशपालवतस्य जयचार्यनामदेवस्य पद्मावतीनामदेवत्याः केलवालवतस्य वेङ्कटेनामदेवस्य ज्योतिनामदेवत्याः वेणुमालवतस्य सत्यनारायणनामदेवस्य सुजयनामदेवत्याः मन्दारनामदेवस्य सीतामहालक्ष्मीनामदेवत्याः दावडम्बारः अष्टरोजमानस्य भट्टालोकस्य लक्ष्मणनामदेवस्य वेङ्कटरामनामदेवत्याः मल्लेवतस्य राजजगन्नामदेवस्य श्रीनामदेवत्याः तेलंगानावतस्य जन्मादवनामदेवस्य वाणीधरनामदेवत्याः उलोकवतस्य जन्मादवनामदेवस्य विजयनामदेवत्याः मध्यपट्टवतस्य जन्मादवनामदेवस्य नन्दिनीनामदेवत्याः उलोकवतस्य नागेश्वरनामदेवस्य अन्नपूर्णामदेवत्याः कौणिवतस्य जन्मादवनामदेवस्य रमादेवनामदेवत्याः कमलवतस्य नीलकुमारनामदेवस्य मणिलक्ष्मीनामदेवत्याः माधववतस्य रामकृष्णनामदेवस्य गीतानामदेवत्याः तदनुलोकस्य जनार्दननामदेवस्य भद्रमनामदेवत्याः मदनुलोकस्य गोविन्दनामदेवस्य सत्यवदनामदेवत्याः पतिनिलवतस्य मुरलीकृष्णनामदेवस्य लावण्यनामदेवत्याः सावणमानां अश्लोजमानस्य उलोकवतस्य नामदेवस्य वीरेन्द्रप्रसादनामदेवस्य सुधीतनामदेवत्याः अग्निलोकस्य सीतानामदेवस्य तेजस्वीनामदेवत्याः मदनुलोकस्य नागेन्द्रनामदेवस्य विजयकृष्णनामदेवत्याः पट्टालोकस्य कृष्णानामदेवस्य वेङ्कटनामदेवत्याः मल्लेवालवतस्य नामदेवस्य अरुणानामदेवत्याः मदनुलोकस्य नागेन्द्रनामदेवत्याः राजदेवनामदेवस्य सुधीतनामदेवत्याः गडवालवतस्य गोपालनामदेवस्य श्रीदेवीनामदेवत्याः गडवालवतस्य कोटेश्वरनामदेवस्य भालमनामदेवत्याः गडवालवतस्य वेङ्कटनामदेवस्य कृष्णकुमारनामदेवत्याः यलमंदिरवतस्य नामदेवस्य उषाकुमारनामदेवत्याः उलोकवतस्य वेङ्कटेश्वरनामदेवस्य अच्छायनामदेवत्याः कमलमरुवतस्य धनवादनामदेवस्य धनक्लेनामदेवत्याः कमलमरुवतस्य कृष्णानामदेवस्य लक्ष्मणामदेवत्याः धनवादनामदेवस्य आर्यवतस्य ओम हरिकृष्णामदेवस्य विजयकुमारनामदेवत्याः चन्द्रवतस्य वेङ्कटेश्वरनामदेवस्य राधानामदेवत्याः श्रीमन्नोत्रोद्भवस्य धनवादनामदेवस्य धीरजनामदेवत्याः अष्टलोयवानस्य इन्वालोकस्य किशोरनामदेवस्य धीलक्ष्मीनामदेवत्याः कमलमतुवतस्य नागाञ्जनेयनामदेवस्य स्वाधीनामदेवत्याः कडिबलवतस्य जन्मनामदेवस्य अधवेरम्बनामदेवत्याः कल्याणेन्द्रवतस्य सत्यनारायणनामदेवस्य सुधारनामदेवत्याः सुजातनामदेवत्याः दावडम्बारां खण्डबलवतस्य अच्छानामदेवस्य शङ्करनागलक्ष्मीनामदेवत्याः कनकबलवतस्य वेङ्कटेशनामदेवस्य अभियकुमारनामदेवत्याः कनकबलवतस्य प्रसादनामदेवस्य सत्यवदनामदेवत्याः निर्णयवतस्य नागेश्वरनामदेवस्य विजयनामदेवत्याः सूर्यचन्द्रवतस्य सत्यनारायणनामदेवस्य विजयनामदेवत्याः देवान्द्रवतस्य सुब्बारावनामदेवस्य कालीश्वरीनामदेवत्याः कमलमन्वतस्य वेङ्कटेश्वरनामदेवस्य लक्ष्मीनामदेवत्याः कमलमन्वतस्य वेङ्कटेश्वरनामदेवस्य नागलक्ष्मीनामदेवत्याः कालिदासवतस्य वेङ्कटनामदेवत्याः वेङ्कटराजेनामदेवस्य उलोकवतस्य केशवनामदेवस्य भूलिकानामदेवत्याः मूलबलमूलबलवतस्य हिडवादनामदेवस्य सरोजनीदेवीनामदेवत्याः कमलमन्वतस्य कोटेश्वरनामदेवस्य फणिकुमारनामदेवत्याः दावडम्बारः अश्वरोजवानस्य गण्डिकुलवतस्य भद्रगणामदेवस्य शुचिरनामदेवत्याः गण्डेकुलवतस्य जयनामदेवत्याः शरन्दैनामदेवस्य चन्द्रमालवतस्य रङ्गनामदेवस्य कृष्णानामदेवत्याः जगन्नाथवतस्य रङ्गनामदेवस्य माधवेनामदेवत्याः पत्रनामदेवस्य जनार्दनामदेवस्य सुष्मानामदेवत्याः पुष्पजगतस्य सुरेशनामदेवस्य लक्ष्मीनामदेवत्याः भास्करवतस्य चन्द्रदेवनामदेवस्य कडिकुमारनामदेवत्याः वेदावतस्य कृष्णकिशोरनामदेवस्य सुरेन्द्रनामदेवत्याः कोमलवतस्य गोपालनामदेवस्य सरोजनामदेवत्याः भारद्वाजवतस्य मृडकृष्णनामदेवस्य त्रिलोकनामदेवत्याः वेदावतस्य भगवनामदेवस्य सत्यवदनामदेवत्याः कोलारवतस्य नारायणनामदेवस्य राधारक्ष्मीनामदेवत्याः कलयवतस्य जगन्नाथनामदेवस्य कृष्णनामदेवत्याः कोमलवतस्य सत्यनारायणनामदेवस्य भगायनामदेवत्याः जागृतानां भारतीयपुत्रस्य देदानामदेवस्य राधिकानामदेवत्याः सनातनमन्त्रवतस्य दुर्गापदानामदेवस्य राजेश्वरीनामदेवत्याः रुद्राक्षवतस्य नागराजनामदेवस्य लैक्यनामदेवत्याः चन्द्रवतस्य नमन्तरनामदेवस्य लक्ष्मीनामदेवत्याः
पूर्णलोकस्य विष्णुमुद्रावधस्य दुर्गानावधस्य कमललोकस्य दत्तैनावधस्य अजयक्षणावधस्य क्षेत्रलोकस्य अजयनावधस्य रजनीनावधस्य गजलोकस्य रामगोपालनावधस्य नागवेङ्कटगुरुस्य नावधस्य गडवरवस्य नागेश्वरानावधस्य रमादेवनावधस्य मार्कण्डेयलोकस्य अमरैनावधस्य सुभद्रावधस्य सतीशनावधस्य रत्नेन्द्रनावधस्य कमलवालोकस्य कृष्णावधस्य आदिलक्ष्मणावधस्य कोमलवधस्य वेङ्कटेश्वरावधस्य धनज्ञानावधस्य वेदसिद्धवधस्य भूषकृष्णावधस्य वामनेनावधस्य लक्ष्मणवधस्य नागेश्वरावधस्य धमादेवनावधस्य वेङ्कटरमणावधस्य रम्यानावधस्य सावलम्बानामश्रोयमानस्य मणिभद्रमत्तस्य अशोकाचार्यनावधस्य लक्ष्मीभवानावधस्य कमलवधस्य जयरामनावधस्य वेङ्कटरामनावधस्य चण्डितमन्त्रोद्भवस्य चण्डितमन्त्रोद्भवस्य मलयनावधस्य कृष्णभवानावधस्य वरदन्त्रमहाजवतस्य जयवादनावधस्य दन्तज्ञानावधस्य पडिपालवधस्य सत्यनारायणावधस्य सत्यवदनावधस्य पवनवधस्य वामहेश्वरनावधस्य प्रमेयनारायणावधस्य उत्तारवधस्य वेङ्कटनारायणावधस्य वेङ्कटनावधस्य पडिपालवधस्य राजगोपालनावधस्य ज्योतिनावधस्य विनयकुमारनावधस्य अश्वरोजमानस्य पडिपालवधस्य वेङ्कटेश्वरनावधस्य लक्ष्मीनावधस्य चन्द्रवधस्य नवकुमारनावधस्य राधानावधस्य कुलवधस्य गुणमणिनावधस्य स्वामीनावधस्य यादावधस्य अजयकुमारनावधस्य रजनीनावधस्य कोमलवधस्य सत्यम्बानावधस्य चन्द्रकुमारनावधस्य रामकुमार कन्दावधस्य देवकुमारनावधस्य ज्योतिनावधस्य कृपालवधस्य यादात्रनावधस्य विशालनावधस्य कौण्डिन्यमहालवधस्य कोण्डलनावधस्य उषानावधस्य ग्रन्थसर्वधस्य रिक्तदानावधस्य जयकुमारनावधस्य बेडवालवधस्य बेडवास्करनावधस्य राधामनावधस्य रघुवंशस्य सत्यनारायणनावधस्य अच्छमनावधस्य बेडवालवधस्य वेङ्कटेश्वरनावधस्य श्रीतमनावधस्य वशिष्ठवधस्य रोजानावधस्य जयवानावधस्य जयमङ्गलविजयनावधस्य गणमोवधस्य रामप्रदानावधस्य राजलक्ष्मीनावधस्य अश्वरोजवानस्य गौरवण्डवधस्य मुक्कण्डनावधस्य कृष्णकुमारनावधस्य सुमनवधस्य चैतन्यमाजनावधस्य राजलक्ष्मीनावधस्य पुट्टालवधस्य सत्यनारायणनावधस्य सरस्वतीनावधस्य बोधनकुलवधस्य सतधरनावधस्य लक्ष्मणावधस्य गोवर्णवधस्य भास्करनावधस्य सुलोचनावधस्य देवजनवधस्य नागवरप्रसादनावधस्य उषानावधस्य तुलसनवधस्य जयवादनावधस्य नागार्जुनावधस्य स्वापनवधस्य रामबाबनावधस्य कल्याणीनावधस्य नरेन्द्रवधस्य गोदावरीनावधस्य लक्ष्मीकान्तमनावधस्य शिववधस्य मोहनवधस्य पार्वतीनावधस्य कोटवलवधस्य रामकृष्णारिणावधस्य सुपलक्ष्मीनावधस्य कोटालवधस्य रामकृष्णारिणावधस्य विजयहरिणावधस्य मधुरावधस्य रामकृष्णनावधस्य विजयनमनावधस्य कमलवधस्य बुलालवनावधस्य नागाञ्जनावधस्य कमलवधस्य वेङ्कटेश्वरनावधस्य कृष्णकुमारनावधस्य यापनवधस्य कृष्णारिणावधस्य कमलमनावधस्य मधुरावधस्य कोटारिणावधस्य वेङ्कटरामनावधस्य कोटालवधस्य कृष्णारिणावधस्य अञ्जलिनावधस्य मधुरावधस्य रामदेवनावधस्य रमादेवनावधस्य मधुरावधस्य नागरिणावधस्य वेङ्कटरामनावधस्य उच्चलवधस्य माधवनावधस्य धननावधस्य नकुलवधस्य नागरिणावधस्य कृष्णवेणावधस्य मधुरावधस्य कोलारिणावधस्य पद्मानावधस्य नगरवधस्य कृष्णारिणावधस्य तिरुपतमनावधस्य राघवम्बारामृष्टवधस्य वेङ्कटदेवकुमारनावधस्य वाणीनावधस्य कलिंगवधस्य पार्वतीनावधस्य सत्यनारायणनावधस्य कमलवधस्य लक्ष्मणनावधस्य पद्मावतीनावधस्य गंगाधरवधस्य वेङ्कटनावधस्य आत्मनावधस्य कमलवधस्य रामकृष्णनावधस्य नागरनावधस्य अच्युतवधस्य राजजगन्नावधस्य स्वाधीनावधस्य बुद्धवधस्य आनन्दवस्त्रानावधस्य लक्ष्मणावधस्य येनवज्रवद्भवस्य नागरिणावधस्य सुनेतनावधस्य पुनरोधस्य जमलारिणावधस्य लक्ष्मी कृष्णवेणावधस्य गौरम्भाय अश्वरोजमानस्य गुरुलोकस्य नारायणनावधस्य गोकण्ठवधस्य जोगङ्गनावधस्य त्रिकान्तनावधस्य गोवर्णवधस्य ऋतुफलवधस्य लावण्यनावधस्य मधुसत्वधस्य जयकुमारनावधस्य सौजन्यनावधस्य विवृतवधस्य सदेवनावधस्य त्रिदेवीनावधस्य अमृतहरवधस्य विनयनावधस्य प्रियाङ्गनावधस्य यज्ञवधस्य मणिचुट्टामयनावधस्य लीलामृतनावधस्य वधस्य वेङ्कटदुर्भारवनावधस्य लक्ष्मीनावधस्य विधुभारवधस्य विरारणीनावधस्य राधमनावधस्य लोकवधस्य जयवदनावधस्य इन्द्राज्योतिनावधस्य कमलवाजवधस्य कृष्णेनावधस्य सावित्रीनावधस्य माधान्तकवधस्य वेणुगोपालकृष्णनावधस्य नागमनावधस्य गणपलवधस्य शनिवदनावधस्य
भास्करनामधेस्ते प्रसन्नलक्ष्मीनामधेस्ते विपुलचन्द्रवन्दस्य मङ्गलानामधेस्ते धनलक्ष्मीनामधेस्ते विपुलवन्दस्य वेङ्कटेश्वरनामधेस्ते निर्मलानामधेस्ते विपुलवन्दस्य राधाकृष्णनामधेस्ते नागमनामधेस्ते विपुलवन्दस्य राजानामधेस्ते नमादेवनामधेस्ते भजनवन्दस्य विजयनामधेस्ते धनलक्ष्मीनामधेस्ते तिरुवन्दस्य माधवनामधेस्ते वेङ्कटेश्वरनामधेस्ते विपुलवन्दस्य वसुवेश्वरनामधेस्ते वेङ्कटमहालक्ष्मीनामधेस्ते धनलक्ष्मीनामधेस्ते श्रीनिवासनामधेस्ते वेङ्कटरामनामधेस्ते चुनावस्य नामधेस्ते लक्ष्मीनामधेस्ते सुभद्रस्य मल्लिकार्जुननामधेस्ते धनलक्ष्मीनामधेस्ते दीक्षितानामधेस्ते पेडबालभोस्ते किशोरनामधेस्ते नामधेस्ते नामधेस्ते अवधवन्दस्य प्रधाननामधेस्ते भवानीनामधेस्ते जम्बावन्दस्य नामधेस्ते नागरक्षनामधेस्ते कमलवन्दस्य कालनामधेस्ते सिद्धनामधेस्ते मौलवन्दस्य नामधेस्ते नामधेस्ते चतुर्वन्दस्य नामधेस्ते आदित्यनामधेस्ते दुर्वादन्दस्य आञ्जनेयनामधेस्ते वेङ्कटरामनामधेस्ते अम्बलवन्दस्य वेङ्कटनामधेस्ते गुणेश्वरनामधेस्ते उत्तरवन्दस्य विजयनामधेस्ते महादेवनामधेस्ते सूर्यवन्दस्य ब्रह्मनामधेस्ते कृष्णकुमारनामधेस्ते प्रसादब्रह्मणवन्दस्य कृष्णमहाराजनामधेस्ते वेङ्कटविजयनामधेस्ते पेरन्द्रवन्दस्य श्रीनिवासनामधेस्ते महादेवनामधेस्ते जयवन्दस्य राजेन्द्रनामधेस्ते सोमदानामधेस्ते पुट्टावन्दस्य नामधेस्ते नगरनामधेस्ते नगरवन्दस्य वेङ्कटकृष्णानामधेस्ते लक्ष्मीनामधेस्ते भोजवन्दस्य नागेन्द्रनामधेस्ते नागराजनामधेस्ते बालचन्द्रवन्दस्य नागराजनामधेस्ते आञ्जनेयनामधेस्ते सारगवन्दस्य वेङ्कटरामनामधेस्ते विजयलक्ष्मीनामधेस्ते नगरेवन्दस्य रामकृष्णानामधेस्ते शिल्पाजनामधेस्ते धनुवन्दस्य अप्रियनामधेस्ते स्वेदासुरानामधेस्ते छत्रवन्दस्य वेङ्कटरामनामधेस्ते लक्ष्मीनामधेस्ते अष्टगोजमानोजमानस्य सूर्यवन्दस्य नामधेस्ते कृष्णकुमारनामधेस्ते नन्दवन्दस्य वेङ्कटनामधेस्ते विजयलक्ष्मीनामधेस्ते आर्यकलवन्दस्य श्रीकरणनामधेस्ते विष्णुप्रियनामधेस्ते नारायणवन्दस्य नामधेस्ते मूलानामधेस्ते पुट्टावन्दस्य वेङ्कटेश्वरनामधेस्ते जनकलवन्दस्य वेङ्कटेश्वरनामधेस्ते सीतमनामधेस्ते कमलनामधेस्ते वेङ्कटनारायणनामधेस्ते धनलक्ष्मीनामधेस्ते नागरवन्दस्य रामकृष्णनामधेस्ते विशाखनामधेस्ते वेङ्कटेश्वरवन्दस्य नागमल्लेश्वरनामधेस्ते नागमनामधेस्ते परिवारवन्दस्य श्रीनिवासनामधेस्ते कृष्णकुमारनामधेस्ते नगरेवन्दस्य जयकान्तिनामधेस्ते कुमारनामधेस्ते नगरेवन्दस्य दुकाननामधेस्ते वन्भानामधेस्ते श्रीवरवन्दस्य मङ्गेनामधेस्ते कुमारनामधेस्ते धृतवन्दस्य विजयनामधेस्ते वरलक्ष्मीनामधेस्ते देवचित्रवन्दस्य कृष्णारामनामधेस्ते धनश्रीनामधेस्ते चन्द्रवन्दस्य वेङ्कटसत्यनारायणनामधेस्ते कृष्णवेणनामधेस्ते उल्लोकवन्दस्य वेङ्कटकृष्णारामनामधेस्ते विभूषणवन्दस्य वेङ्कटेश्वररामनामधेस्ते श्रीदेवीनामधेस्ते स्वाकम्बालामचन्द्रवन्दस्य वेङ्कटदुर्गविजयकुमारनामधेस्ते नागलक्ष्मीनामधेस्ते फणिवरवन्दस्य नागेश्वररामनामधेस्ते नागमनामधेस्ते श्रीधरवन्दस्य आदित्यनामधेस्ते वेङ्कटसुब्रह्मण्यनामधेस्ते पकणवन्दस्य रमेशनामधेस्ते कल्याणीनामधेस्ते पकणवन्दस्य राधाकृष्णमुद्रामधेस्ते सत्यनामधेस्ते वैजयवन्दस्य रमानाथनामधेस्ते कस्तूरीनामधेस्ते आदित्यनामधेस्ते नामधेस्ते अभयनामधेस्ते नामरत्ननामधेस्ते मृदुलवन्दस्य वेङ्कटनामधेस्ते श्रीदेवीनामधेस्ते आदित्यनामधेस्ते नरेन्द्रनामधेस्ते अरुणानामधेस्ते परमदेववन्दस्य वेङ्कटेश्वरनामधेस्ते मणिकुमारनामधेस्ते श्रीधरवन्दस्य वीरनामधेस्ते जगन्नामधेस्ते गुणकुलवन्दस्य वेङ्कटेश्वरनामधेस्ते वेङ्कटरमणनामधेस्ते परिवारवन्दस्य रामकृष्णनामधेस्ते राजेश्वरीनामधेस्ते दानवरवन्दस्य हेमन्तनामधेस्ते हरिविदानामधेस्ते आर्यवन्दस्य वेङ्कटरामकृष्णनामधेस्ते लक्ष्मीनामधेस्ते परिवारवन्दस्य मुरलीकृष्णनामधेस्ते ज्योतिनामधेस्ते आयुर्वादवन्दस्य श्रीनिवासनामधेस्ते भवानीनामधेस्ते षण्डलवन्दस्य श्रीनिवासनामधेस्ते श्रीदेवीनामधेस्ते परिवारवन्दस्य रामकृष्णनामधेस्ते शिवाजीनामधेस्ते सरितानामधेस्ते भास्वादिवन्दस्य रामकृष्णनामधेस्ते सवितानामधेस्ते भवानवन्दस्य रामकृष्णनामधेस्ते स्वामीनामधेस्ते वामदेववन्दस्य राधाकृष्णनामधेस्ते श्रीनामधेस्ते वेङ्कटवन्दस्य रामारावनामधेस्ते रामदूतनामधेस्ते उल्लोकवन्दस्य जयकान्तनामधेस्ते सुमदेनामधेस्ते जम्बारवन्दस्य श्रीकान्तिनामधेस्ते दुर्गाभवानीनामधेस्ते मंगलवन्दस्य नागेश्वरनामधेस्ते उषानामधेस्ते नरेन्द्रवन्दस्य धृतनामधेस्ते रत्नकुमारनामधेस्ते कश्यपगोत्रोद्भवस्य सत्यनारायणनामधेस्ते महालक्ष्मीनामधेस्ते कश्यपगोत्रस्य रामपावनामधेस्ते शान्तकुमारनामधेस्ते नगरवन्दस्य रामकृष्णनरेन्द्रनामधेस्ते रमादेवीनामधेस्ते जननवन्दस्य दामोदरनामधेस्ते द्रविडनामधेस्ते विजयवन्दस्य वेङ्कटेश्वरनामधेस्ते लीलावतीनामधेस्ते विजयवन्दस्य श्रीनिवासनामधेस्ते उमावल्लभनामधेस्ते नामवन्दस्य
पूर्णचन्द्रदेवनामधेस्ते नवदानामधेवत्या गङ्गावत्रस्य तपराजनामधेस्ते राणीनामधेवत्या चन्द्रदेवत्रस्य शिवकुमारनामधेस्ते लक्ष्मीकान्तनामधेवत्या गङ्गदेवावत्रस्य शिवराजनामधेस्ते देवीनामधेवत्या कुटिलवत्रस्य कृष्णार्जुनामधेस्ते नामधेवत्या महादेवत्रस्य गङ्गानामधेस्ते नागनामधेवत्या कोटावत्रस्य गोविन्दनामधेस्ते सलक्ष्मीनामधेवत्या वैभवत्रस्य बाहुनामधेस्ते विजयनामधेवत्या पालनवत्रस्य सत्यारेड्डिनामधेस्ते राधानामधेवत्या व्यापारवत्रस्य विद्वानामधेवत्या योगीनामधेवत्या भवनजगत्रस्य जगन्नाथनामधेस्ते राणीनामधेवत्या वैभवत्रस्य हरिजनामधेस्ते वेङ्कटलक्ष्मीनामधेवत्या सुब्रह्मण्यनामधेस्ते वैभवत्रस्य मुरळीकृष्णनामधेस्ते कृष्णकुमारनामधेवत्या वैभवत्रस्य वेणुगोपालनामधेस्ते अरुणानामधेवत्या चन्द्रमहाजगत्रस्य कृष्णनामधेस्ते जलदेवत्रस्य माहेश्वरनामधेस्ते पद्मावतीनामधेवत्या भारतमहाजगत्रस्य पार्वतीनामधेस्ते वेङ्कटलक्ष्मी पद्मावतीनामधेवत्या गंगाधरवत्रस्य सज्जानामधेवत्या शुक्लासंपत्तनामधेस्ते गंगाधरवत्रस्य सीतारामनामधेस्ते वेङ्कटरमणामधेवत्या जलदेवत्रस्य हनुमन्तरामनामधेस्ते राजेश्वरीनामधेवत्या वेङ्कटरमणस्य सन्देवनामधेस्ते जङ्गेतनामधेवत्या पावलरवत्रस्य रङ्गार्जनामधेस्ते वेङ्कटरामनामधेवत्या पद्मनवत्रस्य साहिबस्मृतनामधेस्ते श्रीनामधेवत्या वसन्तरवत्रस्य श्रीनामधेवत्या जयविघ्नेशनामधेस्ते चन्द्रिकानामधेवत्या मेघनवत्रस्य जगन्नाथनामधेस्ते विजयहरिनामधेवत्या चित्रफलवत्रोद्भवस्यामधेस्ते त्रिदेवीनामधेवत्या कवचवत्रस्य रामनामधेस्ते इन्द्रनामधेवत्या कुटुम्बानामश्रोमानुष्या श्रीमलवत्रस्य नागराजनामधेस्ते कल्पनानामधेवत्या कमलवत्रस्य जगन्नाथनामधेस्ते पद्मावतीनामधेवत्या मित्रवत्रस्य सर्वेश्वरनामधेस्ते मल्लेश्वरीनामधेवत्या जगन्नाथवत्रस्य श्रीनभाजनामधेस्ते कृष्णकुमारनामधेवत्या विष्णुपालवत्रस्य नागराजनामधेस्ते शोभानामधेवत्या चन्नकरवत्रस्य कृष्णनामधेस्ते कुलमनामधेवत्या जगन्नाथवत्रस्य पालमनामधेस्ते रोजनामधेवत्या अष्टयोजवारदोजवास्ते धृतकवत्रस्य सत्यनारायणनामधेस्ते सौभाग्यवतनामधेवत्या जगन्नाथवत्रस्य अन्यनामधेस्ते मेघनामधेवत्या परिवारवत्रस्य राघवेश्वरनामधेस्ते राधानामधेवत्या शिवकरवत्रस्य राजनामधेवत्या गोपालकृष्णनामधेस्ते गुरुदेववत्रस्य नगेश्वरनामधेस्ते नागश्रीनामधेवत्या कमलवत्रस्य जगन्नाथनामधेस्ते रामदेवनामधेवत्या कमलवत्रस्य गोवर्धननामधेस्ते वेङ्कटविजयकुमारनामधेवत्या यदुवत्रस्य कृष्णार्जुनामधेस्ते लक्ष्मीनृतमनामधेवत्या कुटुम्बानामश्रोजमानदोजमानस्य कर्णपूर्ववत्रस्य मुत्तयनामधेस्ते झांसेनामधेवत्या कुम्भारवत्रस्य मनदारनामधेवत्या भुवनकुमारनामधेस्ते दुर्गाभुवननामधेवत्या यल्लावत्रस्य श्रीनिवासरामनामधेस्ते उषारानामधेवत्या कनकपूर्ववत्रस्य रामाञ्जननामधेस्ते भुवेकुमारनामधेवत्या देवचक्रवत्रस्य कोटेश्वरनामधेस्ते नागभोजननामधेस्ते रामदेवनामधेवत्या कनकपूर्ववत्रस्य नृसिंहनामधेस्ते राजेश्वरी राजराजेश्वरीनामधेवत्या वीरमाधवत्रस्य वेङ्कटेश्वरनामधेस्ते सुशेषनामधेवत्या प्रभावत्रस्य वेदान्तनामधेस्ते कृष्णकुमारनामधेवत्या वीरेन्द्रवत्रस्य नागेश्वरनामधेस्ते भद्रमनामधेवत्या जलदेवत्रस्य घैटवनामधेस्ते ज्योतिनामधेवत्या बुद्रवत्रस्य गुरुप्रसादनामधेस्ते प्रशान्तनामधेवत्या सग्रहवत्रस्य जगन्नाथनामधेस्ते वसन्तनामधेवत्या लोपल రండి कनकपूर्ववत्रस्य श्रीनिवास सीतारामनामधेस्ते श्रीनिवासरामनामधेस्ते कृष्णकुमारनामधेवत्या गणेशवत्रस्य नागेश्वरनामधेस्ते कोटेश्वरीनामधेवत्या कमलधरवत्रस्य ब्रह्मणामधेस्ते वेङ्कटरमणामधेवत्या जगन्नाथवत्रस्य रामपावनामधेस्ते श्रीकन्यानामधेवत्या कमलवाजवत्रोद्भवस्य लक्ष्मीनारायणनामधेस्ते नागरनामधेवत्या कमलवाजवत्रोद्भवस्य आनन्दरामनामधेस्ते अञ्जलिकुमारनामधेवत्या मन्दिरवत्रस्य वेङ्कटेश्वरनामधेस्ते तिरुपतमनामधेवत्या कर्णवत्रस्य श्रवणनामधेस्ते कवचानामधेवत्या कलकटवत्रस्य भोजनामधेस्ते गङ्गम्मनामधेवत्या जगन्नाथनामधेस्ते नामधेवत्या मन्महर्षवत्रस्य वेङ्कटेश्वरनामधेस्ते धर्मादेवनामधेवत्या कमलवत्रस्य अन्यनामधेस्ते वेङ्कटेश्वरनामधेस्ते शिवलक्ष्मीनामधेवत्या गमनवाजवत्रोद्भवस्य वेङ्कटेश्वरनामधेस्ते शिवलक्ष्मीनामधेवत्या चिटिवटवत्रस्य ऋतुवनामधेस्ते कृष्णकुमारनामधेवत्या जगन्नाथवत्रस्य जवलयनामधेस्ते दुर्गानामधेवत्या शिवभद्रस्य रामनामधेस्ते अनपूर्णनामधेवत्या मधुरवत्रस्य श्रीनिवासनामधेस्ते वेङ्कटरमणामधेवत्या कमलवाजवत्रस्य वेङ्कटेश्वरनामधेस्ते तिरुपतमनामधेवत्या बालद्वारवत्रस्य आञ्जनेयनामधेस्ते भवानीनामधेवत्या विप्पलवत्रस्य रामकृष्णनामधेस्ते नागरनामधेवत्या शिवभद्रवत्रस्य तिरुमलयनामधेस्ते श्रीलक्ष्मीनामधेवत्या वज्रनगरवत्रस्य नागेन्द्राजनामधेस्ते वाणीनामधेवत्या श्रीवत्रवत्रस्य माधवनामधेस्ते राजेश्वरीनामधेवत्या जलवारवत्रस्य गैरवनामधेस्ते रत्नमनामधेवत्या कमलवाजवत्रस्य श्रीनिवासरामनामधेस्ते पद्मावतीनामधेवत्या कमलवाजवत्रस्य गोपालकृष्णनामधेस्ते सिन्धूरामनामधेवत्या कमलवाजवत्रस्य आञ्जनेयनामधेस्ते मन्मनामधेवत्या
ताडिगोत्रस्य वेणुगोपालनामधेयस्य सुधारनामधेयस्य कुलगोत्रस्य किशोरकुमारनामधेयस्य चन्द्रनामधेयस्य पवनगोत्रस्य विच्चयनामधेयस्य वेङ्कटरामनामधेयस्य आदावनम्बार जलैरगोत्रस्य वरुणेकृष्णनामधेयस्य लीलावतीनामधेयस्य नवलगोत्रस्य नारायणनामधेयस्य राधमनामधेयस्य जलैरगोत्रस्य मन्त्रनामधेयस्य राणीनामधेयस्य चन्नैरगोत्रस्य रामकृष्णनामधेयस्य राघवनामधेयस्य दर्शनगोत्रस्य वेङ्कटेश्वरनामधेयस्य विजयनगरनामधेयस्य जयगोत्रस्य वेङ्कटेनामधेयस्य सत्यवदनामधेयस्य जम्बगोत्रस्य देवानामधेयस्य सत्यवदनामधेयस्य दावनम्बार कुलोरगोत्रस्य वेङ्कटेश्वरनामधेयस्य कृष्णवेणामधेयस्य वेणुगोत्रस्य हरिकृष्णनामधेयस्य माधवीनामधेयस्य कमलमधोत्रस्य वेणुवामनामधेयस्य शिवपार्वतीनामधेयस्य मिथिलगोत्रस्य वेङ्कटकृष्णप्रधाननामधेयस्य श्रीदेवीनामधेयस्य धरणगोत्रस्य वेङ्कटेश्वरनामधेयस्य राधानामधेयस्य जयगोत्रस्य दुर्गानामधेयस्य श्रीलक्ष्मीनामधेयस्य गङ्गागोत्रस्य श्रीरोजमानस्य गुणागोत्रस्य राधिकेकर्णनामधेयस्य अनुषानामधेयस्य वेणुगोत्रस्य वेङ्कटेश्वरनामधेयस्य कल्याणीनामधेयस्य दावनम्बारः श्रीरोजमानस्य कमलमधोत्रस्य मन्त्रनामधेयस्य वीणानामधेयस्य गोनागोत्रस्य रामगोत्रस्य माधवेन्द्रनामधेयस्य माधवीगोत्रस्य रामकृष्णनामधेयस्य राघवनामधेयस्य मानवगोत्रस्य वेङ्कटेन्द्रनामधेयस्य वेङ्कटरमणामधेयस्य पद्मगोत्रस्य चन्द्रशेखरनामधेयस्य श्रीलक्ष्मीनामधेयस्य गोपालगोत्रस्य श्रीनिवासनामधेयस्य पद्मावतीनामधेयस्य शिवगोत्रस्य वरदानामधेयस्य कृष्णनामधेयस्य जयगोत्रस्य आञ्जनेयनामधेयस्य राधमनामधेयस्य दावनम्बारः गौण्यमहागोत्रस्य जयप्रसादनामधेयस्य लक्ष्मीनामधेयस्य वेङ्कटगोत्रस्य वेङ्कटेश्वरनामधेयस्य वेङ्कटसत्यमणीनामधेयस्य मधुरगोत्रस्य कोटिनामधेयस्य रावाणीनामधेयस्य जयगोत्रस्य उदयनामधेयस्य अलवेरनामधेयस्य कमलमधोत्रस्य उद्धटनामधेयस्य सावित्रीनामधेयस्य धारागोत्रस्य आञ्जनेयनामधेयस्य वसन्तनामधेयस्य चित्रगोत्रस्य सन्दीपकुमारनामधेयस्य श्रुतिनामधेयस्य माधवगोत्रस्य जगदीशनामधेयस्य अभिषेकनामधेयस्य जनगोत्रस्य वेङ्कटेश्वरनामधेयस्य पुल्लमनामधेयस्य दावनम्बार अभोधगोत्रस्य शिवप्रसादनामधेयस्य वेङ्कटाचलनामधेयस्य लक्ष्मीकुमारनामधेयस्य मुनगोत्रस्य मुत्तैवामनामधेयस्य शिशुकुमारनामधेयस्य कमलमधोत्रस्य कमलमधोत्रस्य जयलक्ष्मीनामधेयस्य तिरुपतिनामधेयस्य श्रीलक्ष्मीभवानीनामधेयस्य कमलमधोत्रस्य गोविन्दनामधेयस्य रजनीनामधेयस्य नगलगोत्रस्य गोवर्धननामधेयस्य गोविन्दनामधेयस्य दशरथगोत्रस्य जोगोत्रनामधेयस्य वार्गवीनामधेयस्य कमलमधोत्रस्य कृष्णनामधेयस्य सुजातनामधेयस्य गोत्रस्य रमेशनामधेयस्य श्रीजातनामधेयस्य विभागोत्रस्य रामानामधेयस्य वेङ्कटरमणनामधेयस्य सावनम्बारां गिरिभागोत्रस्य सत्यवेरवेङ्कटसुधाकरनामधेयस्य लीलानामधेयस्य वेदभागोत्रस्य मधुरनामधेयस्य लक्ष्मीनामधेयस्य आयुर्वेदगोत्रस्य वेङ्कटनामधेयस्य कृष्णवेणामधेयस्य येलुभागोत्रस्य वेङ्कटनामधेयस्य स्वाधीनामधेयस्य वृद्धगोत्रस्य राजीवनामधेयस्य रमादेवनामधेयस्य जगन्नाथगोत्रस्य भोनामधेयस्य नागरनामधेयस्य भोनगोत्रस्य प्रधाननामधेयस्य लक्ष्मीनामधेयस्य कमलमधोत्रस्य कृष्णकुमारनामधेयस्य कल्याणगोपीनामधेयस्य रमादेवनामधेयस्य दावनम्बार रघुनाथगोत्रस्य सत्यनारायणराजनामधेयस्य सुधीरनामधेयस्य जनगोत्रस्य नागकृष्णनामधेयस्य वेङ्कटरमणागोत्रनामधेयस्य धर्मगोत्रस्य महेश्वरनामधेयस्य सोमदानामधेयस्य वेणुगोत्रस्य वेङ्कटेश्वरनामधेयस्य शुभमनामधेयस्य जगन्नाथगोत्रस्य कृष्णारण्यनामधेयस्य भारतमनामधेयस्य काकगोत्रस्य श्रीनिवासनामधेयस्य वाणीनामधेयस्य मधुरगोत्रस्य लक्ष्मीनामधेयस्य लक्ष्मीनामधेयस्य भद्रगोत्रस्य लक्ष्मीनामधेयस्य धीरनामधेयस्य दुष्णगोत्रस्य पुलारनामधेयस्य श्रावणनामधेयस्य कटापतिगोत्रोद्भवनामधेयस्य जातनामधेयस्य सुगोत्रस्य वेङ्कटेश्वरनामधेयस्य वेङ्कटरामनामधेयस्य गन्धर्वगोत्रस्य विष्णुप्रसादनामधेयस्य श्रीदेवीनामधेयस्य पुनगोत्रस्य नामधेयस्य रङ्गमनामधेयस्य पुट्टगोत्रस्य श्रीनामधेयस्य नागकृष्णवेणामधेयस्य चक्रगोत्रस्य वेङ्कटेश्वरनामधेयस्य लक्ष्मीवसुन्धरादेवीनामधेयस्य जयगोत्रस्य हरिकृष्णनामधेयस्य साई कृष्णनामधेयस्य गोपमनामधेयस्य जयगोत्रस्य वेङ्कटकृष्णनामधेयस्य श्रावणीनामधेयस्य सावनम्बारां पडिवागोत्रस्य वेङ्कटेश्वरनामधेयस्य शुभनमनामधेयस्य युवागोत्रस्य सीतारामनामधेयस्य निधमानामधेयस्य मुक्तागोत्रस्य राधाकुमारनामधेयस्य गोपालगोत्रस्य रामानामधेयस्य लक्ष्मणामधेयस्य नागमनेन्द्रगोत्रस्य दुर्गैनामधेयस्य विद्यमनामधेयस्य गोनागोत्रस्य नागेश्वरनामधेयस्य पद्मावतीनामधेयस्य नागलोत्रस्य रमेशनामधेयस्य मुञ्जीरनामधेयस्य दावनम्बार भद्रदत्तगोत्रस्य शङ्कराचार्यनामधेयस्य राजा नागलक्ष्मीनामधेयस्य भोजनगोत्रस्य वेङ्कटेश्वरनामधेयस्य अमृतकुमारनामधेयस्य जगन्नाथगोत्रस्य राधानामधेयस्य कृष्णनामधेयस्य विष्णुगोत्रस्य गोवर्धननामधेयस्य कृष्णकुमारनामधेयस्य वरदगोत्रस्य कृष्णनामधेयस्य कृष्णमनामधेयस्य नारायणगोत्रस्य रामकृष्णनामधेयस्य भाग्यलक्ष्मीनामधेयस्य कमलगोत्रस्य नागच्युतरामनामधेयस्य अन्यनामधेयस्य कुमारनामधेयस्य गङ्गाधरगोत्रस्य विच्चयवत्ताञ्जनेयनामधेयस्य वेङ्कटरमणनामधेयस्य दावनम्बार श्रीगणगोत्रस्य अनुराधेयनामधेयस्य शान्तकुमारनामधेयस्य कमलगोत्रस्य जगन्नाथनामधेयस्य आञ्जनेयनामधेयस्य सावित्रीनामधेयस्य माधवगोत्रस्य सुब्बारवनामधेयस्य कृष्णकुमारनामधेयस्य माधवगोत्रस्य
नामधस्य लक्ष्मी धरनामधस्य माघान्तरोधस्य भवेगवानामधस्य नव्य कृष्णवानामधस्य निर्मधस्य चरसंजय नामधस्य नागमनामधस्य विवारोधस्य अनुरंगनामधस्य योगानामधस्य लक्ष्मीनामधस्य वैधरवधस्य कृष्णानामधस्य विभावनामधस्य दौडम्बारामधस्य कृष्णानामधस्य सत्यवदनामधस्य दौडम्बाराम कौण्डन्यसरोधस्य नागेश्वरनामधस्य कृष्णदेवीनामधस्य पशुफलवधस्य जवानामधस्य प्रमेयनामधस्य नटिमठवधस्य चन्द्रनामधस्य संज्ञानामधस्य विवारोधस्य नागेश्वरनामधस्य वीरमनामधस्य विडवरवधस्य नरवनामधस्य विजयनामधस्य विवारोधस्य विलयनामधस्य दुर्गानामधस्य दौडम्बाराम विडवरवधस्य कोटेश्वरनामधस्य पणवरवधस्य वेंकटेश्वरनामधस्य नागेश्वरनामधस्य नाथवधस्य सुभानामधस्य कृष्णमार्यनामधस्य रमादेवनामधस्य विडवरवधस्य जन्मनामधस्य रमादेवनामधस्य विडवरवधस्य नरसिंहनामधस्य चन्द्रनामधस्य कण्डरवधस्य कृष्णानामधस्य राजेन्द्रनामधस्य पहिलबालवधस्य रामानामधस्य संयुक्तनामधस्य जाडिवलवधस्य रामभावनामधस्य निर्मलानामधस्य जाडम्बानामधस्य गोवेकृष्णनामधस्य नागसंध्यानामधस्य चेभोरवधस्य नागैनामधस्य रामान्यनामधस्य जलजवधस्य कृष्णप्रधानामधस्य विजयनामधस्य नगरवधस्य वेंकटनामधस्य राजेन्द्रनामधस्य गौरवधस्य नवेदकुमारनामधस्य वेंकटनवेदकुमारनामधस्य लक्ष्मीनामधस्य रेतरवधस्य रामनामधस्य नागलक्ष्मीनामधस्य मनोरवधस्य अनन्तनामधस्य रमादेवनामधस्य वैरवधस्य रमानामधस्य श्रीनामधस्य कमलवधस्य कृष्णनामधस्य भाग्यमनामधस्य गौरवमाला नाभिनवधस्य प्रागरवधस्य विजयलक्ष्मीनामधस्य चन्द्रवधस्य गुरुप्रधानामधस्य राजलक्ष्मीनामधस्य लोकवधस्य कोटेश्वरनामधस्य नागदेवनामधस्य धामनामधस्य रामानुजनामधस्य श्रीराजनामधस्य कुमारवधस्य कृष्णारामनामधस्य श्रीजगन्नामधस्य कुमारवधस्य जगदानन्दनामधस्य नागेन्द्रनामधस्य लोकवधस्य रामभावनामधस्य कृष्णवारनामधस्य कनकवधस्य देवादिनामधस्य सीतानामधस्य दावरम्बार श्रीरोजवासोजवासस्य गैरवधस्य जगमानामधस्य कृष्णनामधस्य कमलवधस्य वेंकटवरप्रधानामधस्य विशाखनामधस्य चन्द्रवधस्य वेदकेशवनामधस्य कवितानामधस्य धनवधस्य कृष्णानामधस्य लक्ष्मणामधस्य वन्दनवधस्य देवायनामधस्य ज्योतिनामधस्य ताळ्ळूरुवधस्य जयनामधस्य वरलक्ष्मीनामधस्य पुत्रवधस्य वेंकटेश्वरनामधस्य उत्पादेनामधस्य चन्द्रवधस्य रमेशनामधस्य हेमानामधस्य गौरम्बानामधस्य उत्पादनामधस्य वाणीनामधस्य जडभरवधस्य ऋतुभरनामधस्य कमलवधस्य निर्वाणनामधस्य माहेश्वरीनामधस्य वृषभवधस्य प्रधानामधस्य शैववाणीनामधस्य वेन्द्रवधस्य नागेश्वरनामधस्य भद्रमनामधस्य कनकदानवधस्य कुमारनामधस्य सुधारनामधस्य दोलवधस्य निर्वाणनामधस्य नित्यमनामधस्य परिवारवधस्य राजेश्वरीनामधस्य वामहेश्वरनामधस्य कमलवधस्य वेंकटेश्वरनामधस्य अन्यमनामधस्य मार्कण्डेयवधस्य नागेश्वरनामधस्य अरुषानामधस्य कमलवधस्य नामधस्य द्रवदनामधस्य जम्बुवधस्य श्रीनिवासनामधस्य नागेश्वरनामधस्य गंगाधरवधस्य प्रधानामधस्य पद्मानामधस्य गोमलवधस्य जगन्नाथनामधस्य रमादेवनामधस्य गोमलवधस्य वेंकटेश्वरनामधस्य लक्ष्मीनामधस्य भुवनलोकधस्य केशवनामधस्य देवीनामधस्य अष्टरोजमानोजमाष्टप्रियावधस्य सुभलक्ष्मीनामधस्य गंगाधरनामधस्य प्रधानामधस्य वरवधस्य गोपैनामधस्य रमादेवनामधस्य केन्द्रवधस्य जगदर्मेश्वरनामधस्य सीतानामधस्य नागेन्द्रनामधस्य राधानामधस्य हरिवरवधस्य वीरनामधस्य तुलसीनामधस्य चन्द्रवधस्य नागराजनामधस्य लक्ष्मीनामधस्य उज्ज्वलनामधस्य कमलनामधस्य अंजनामधस्य कृष्णवीरनामधस्य धृणानामधस्य अष्टरोजमानस्य विभोगं చెప్పండి మురళీగోత్రోద్భవस्य పేరు మురళీకృష్ణనామధस्य नागेन्द्रनामधस्य वेंकटेश्वरनामधस्य राधमनामधस्य क्षेमस्य देवजयावहायोभिद्वयाभि मनावर्धमन्यपवदोधय नमो नमः नमस्ते अस्तु धन्मनेवाभ्यां नमो नमः या धैर्यस्य नमः भगवते नमः यादवदयानोद्रन्दे या देवधस्य वासोभोरावागाधे या सर्वान्तमया वरदन्दाविजाविहे या परम्परसंधस्ते वरदस्तमेवाङ्गत्रदां वरवाचुवन्दे प्रथम जगद शुभेरमतिरात्वागरदास्तावधानस्तरुवामत्येकदाहेस्माकं
अथो ये सर्वरोहन्ते ध्यानं नमोरहं प्रपञ्चं नमस्कृभयारात्रियोज्ये याश्चर्येष्टाह्यवत्परामोहभगवान् नमो हृदयाय हृदयाय नमस्कृभ्याय धनान्याय नमाभन्याय रक्षाय नमस्कृभाय प्रदस्कृभाय नमाजराय हृदयाय नमस्कृराय वन्दनाय नमाभ्रमणाय वरोधराय नमः भल्वराय गमनाय नमः कृताय स्तुतिराय नमः विष्णुराय कृताय नमः धोताय प्रहदाय रोधनाय नमोदयाय नमस्कृष्णाय भयाय नमस्काराय सुगमाय नमस्काराय हृदयाय नमोनाध्याय वन्दनाय नमः कोप्याय वाक्याय नमः भक्ष्याय भक्ष्याय नमः वैद्याय बुद्ध्याय नमः इन्द्रियाय दत्याय नमः वाच्याय रज्ञाय नमः वास्तव्याय वास्तवाय ओम हर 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 नमः शिवाय भद्राय नमस्काराय अनाय नमः शंखाय पशुपतये नमो ग्राह्य हेमाय नमः ग्रहवाय वैवधाय नमः हंद्राय नमः क्षभ्य हरिगाय नमस्काराय नमस्तुभवे नमः भवाय नमः शंकराय नमः स्तराय नमः शिवाय शिवदर